इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमंत्री निर्धन कल्याण अन्न योजना अग्रिमेभ्यः 5 वर्षेभ्यः संवर्धयिष्यते इति प्रधानमंत्री नरेंद्र मोदी उद्घोषितवान्। नेपाले आगतात् भूकम्पात् मृतकानां संख्या 40% जाता। प्रधानमन्त्रिणा श्री नरेंद्र मोदिना स्वीय दुःखम् अभिव्यक्तम् उक्तं च यत् संवेदनावधौ एतस्यां भारतं नेपालदेशीय जनैः सह उपस्थितं वर्तते। काठमाण्डुनगरे भारतीय दूतावासेन भारतीय जनान् सहायतार्थम् आपात्कालिकी दूरभाष संख्या अपि प्रसारिता। पाकिस्तानदेशे पंजाब प्रान्तस्य मियावली क्षेत्रे वायुसेना प्रशिक्षण केन्द्रे अद्य प्रातः आयुधधारी आक्रमणकारिभिः कानिचित् विमानानि ध्वस्तीकृतानि। अपि च ICC इति पुरुषाणां क्रिकेट विश्वचषक प्रतिस्पर्धायां न्यूजीलैंड पाकिस्तान दलयोर्मध्ये बेंगलुरु नगरस्य M चिन्नास्वामी क्रीडाङ्गणे प्रतिस्पर्धा प्रचलति। तत्रैव द्वितीया प्रतिस्पर्धा अहमदाबादस्य नरेंद्र मोदी क्रीडाङ्गणे इंग्लैंड ऑस्ट्रेलिया देशयोर्मध्ये प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमंत्री निर्धन कल्याण अन्न योजना अग्रिमेभ्यः 5 वर्षेभ्यः संवर्धिता इति प्रधानमंत्री नरेंद्र मोदी उद्घोषितवान्। अस्याः योजनायाः अन्तर्गतम् अशेषे देशे 80 कोटि निर्धन जनेभ्यः प्रतिमासं 5 किलोग्राममितं खाद्यान्नं निःशुल्करूपेण प्रदास्यते। ध्यातव्यं वर्तते यत् इयं योजना अस्य वर्षस्य दिसम्बर मासे समाप्ता भविष्यति, येन हि प्रधानमन्त्रिणा निर्णयो अयं निर्णीतः। प्रधानमन्त्रिणा निगदितं यत् प्रशासनस्य ध्येयं निर्धनानां कल्याणं विद्यते। छत्तीसगढ़े प्रवर्तन निदेशालयेन विहितं कार्याचरणम् उल्लेखयन् असौ समुदीरितवान् यत् छत्तीसगढ़स्य प्रशासनेन स्पष्टीकरणीयं यत् महादेव ऐप इति तन्त्रांशस्य प्रकरणस्य आरोपिभिः सह तेषां सम्बन्धः कीदृशो वर्तते। नेपाले आगतात् भूकम्पात् मृतकानां संख्या 40% जाता। ह्यः रात्रौ नेपालदेशस्य उत्तरपश्चिमीय भागे 6.4 मितात् रिएक्टर स्केल मितात् आगतात् भूकम्पात् 55% जनाः व्रणिताः जाताः। भूकम्पः तदा आगतः यदा सर्वे जनाः निद्रायाम् आसन्। नेपालदेशीयस्य दूरदर्शनानुसारि जाजरकोट रकूम जनपदौ भूकम्पात् एतस्मात् अत्यधिक प्रभावितौ जातौ। अधिकारिभिः कथितं यत् मृतकेषु जाजरकोटस्य नलगढ़ पालिकायाः उपमहापौरः सरिता सिंहः अपि समाविष्टो वर्तते। राष्ट्रीय भूकंप निरीक्षण अनुसंधान केन्द्रेण प्रख्यापितं यत् ह्यः दुरापन्नस्य भूकम्पस्य अनन्तरं 49% वारं कम्पनम् अनुभूतम्। अत्रान्तरे प्रधानमन्त्रिणा पुष्पकमलदहल प्रचण्डेन प्रभावितानां क्षेत्राणां निरीक्षणं कृतम्। तत्रैव साहाय्योद्धार कार्याणि प्रचलन्ति। काठमाण्डुनगरे भारतीय दूतावासेन सहायतार्थम् आपात्कालिकी दूरभाष संख्या 007975313807 इति प्रसारिता। प्रधानमन्त्रिणा नरेंद्र मोदिना नेपालदेशे भूकम्पहानौ स्वीय दुःखम् अभिव्यक्तम्। एकस्मिन् सन्देशपटले असौ कथितवान् यत् संवेदनावधौ एतस्यां भारतं नेपालदेशीय जनैः सह उपस्थितं वर्तते। यथासम्भव प्रयासाय अपि तत्परं वर्तते। अस्माकं संवेदनाः प्रभावितेभ्यः जनेभ्यः सर्वदा सन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केरल उच्च न्यायालयेन सर्वेषु धार्मिकस्थानेषु प्रतिकूलसमये स्फोटकपदार्थेषु प्रतिबन्धः
प्रख्यापितः। एकस्मिन् आदेशे न्यायमूर्तिना अमित रावलेन अधिकारिणः निर्दिष्टः यत् तैः अवैधरूपेण संग्रहिताः स्फोटकपदार्थाः अन्वेष्टितव्याः। न्यायालयेन कथितं यत् भगवत्प्रसन्नतायै केषुचिदपि शास्त्रेषु स्फोटकपदार्थानां प्रयोगः अस्वीकरणीयो विद्यते। राष्ट्रियराजधान्यां दिल्ल्यां वायुगुणवत्ता गभीरस्तरम् अधिगच्छति। अद्य सम्पूर्ण राष्ट्रियराजधानीक्षेत्रे धूमस्य स्थूलस्तरं दरीदृश्यते। केन्द्रीयप्रदूषणनियन्त्रणमण्डलानुसारि अद्य प्रातः 7 वादने दिल्ल्यां वायुगुणवत्तासूचकाङ्कः 40,400 समङ्कितः। दिल्ल्याः उपराज्यपालेन VK सक्सेना इत्यनेन ह्यः वायुगुणवत्तायाः समीक्षायै आपातकालिकोपवेशनं समाहूतम्। एतस्मिन् उपवेशने वायुगुणवत्तासम्बन्धोपायेषु चर्चा समनुष्ठिता। सहैव सामान्यनागरिकेभ्यः सर्वे उपायाः सम्मिलिताः आसन्। वायुप्रदूषणं न्यूनीकर्तुं सर्वे उपायाः अपि पुनरावर्तिताः तेन। अखिलभारतीयायुर्विज्ञानसंस्थानस्य दिल्ल्याः औषधिविभागस्य प्रमुखेण डॉक्टर अनन्तमोहेन आकाशवाण्याः वार्ताहरः सूचितः यत् जनाः गृहे एव वसेयुः, वरिष्ठनागरिकाः, बालाः, हृदयसम्बन्धरोगिणश्च विशेषरूपेण स्वीयोपचारं कुर्वन्तु इति। केन्द्रीयगृहसहकारिता मन्त्रिणा भाजपेति दलस्य वरिष्ठनेत्रणा अमित शाहेन अद्य मध्यप्रदेशस्य शिवपुरी जनपदस्य करैरा क्षेत्रे एका जनसभा सम्बोधिता। अनुच्छेदं 77+300 महिला आरक्षण विधेयकं चावलम्ब्य असौ प्रावोचत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रशासनं निर्णयनिर्माणस्य प्रशासनम् अस्ति। अत्रावसरे केन्द्रीयमन्त्री ज्योतिरादित्य सिन्धिया अपि उपवेशनमिदं सम्बोधितवान्। वरिष्ठः नेता राजनाथसिंहः राज्यस्यास्य भिण्ड जनपदस्य गोहद क्षेत्रे जनसभां सम्बोधितवान्। पाकिस्तानदेशे पंजाब प्रान्ते वायुसेनाप्रशिक्षणकेन्द्रे अद्य प्रातः आयुधधारी आक्रमणकारिभिः 3 विमानानि ध्वस्तीकृतानि। पाकिस्तानस्य सेनया एकस्मिन् वक्तव्ये प्रोदीरितं यत् भुशुण्डिकाधारिभिः पाकिस्तान वायुसेनायाः मियावली प्रशिक्षणकेन्द्रे आक्रमणं कृतं, परञ्च सैनिकैः 3 आतङ्कवादिनः व्यापादिताः। ह्यः पाकिस्तानस्य बलूचिस्तानस्य खैबर पख्तूनख्वा प्रान्तयोः आतङ्कवादिभिः 15 सैनिकाः मारिताः। गोवायां 37तमायां राष्ट्रियक्रीडायां महाराष्ट्रं 63 सुवर्णपदकैः सह सातत्येन 69,100 पदकानि विजितवत्। सर्विसेस् स्पोर्ट् कंट्रोल इत्यनेन 50 स्वर्णपदकैः सह 94 पदकानि स्वीकृतानि। एतेन सहैव महाराष्ट्रं शीर्षस्थानं भजते। ICC इति पुरुषाणां क्रिकेट विश्वचषक प्रतिस्पर्धायां न्यूजीलैंड पाकिस्तान दलयोर्मध्ये बेंगलुरु नगरस्य M चिन्नास्वामी क्रीडाङ्गणे सम्प्रति प्रतिस्पर्धा प्रचलति। पाकिस्तानेन पदकं विजित्य कन्दुकक्षेपणं स्वीकृतं। तत्रैव द्वितीया प्रतिस्पर्धा अहमदाबादस्य नरेन्द्रमोदी क्रीडाङ्गणे इंग्लैंड ऑस्ट्रेलिया देशयोर्मध्ये भवति। इंग्लैंड दलेन पदकं विजित्य कन्दुकक्षेपणं स्वीकृतम्। प्रियाः श्रोतारः, संस्कृतजगता सम्बद्धैः क्रियाकलापैः संवलितस्य साप्ताहिकी इति विशिष्टकार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः अथ न्यूज़ ऑन AIR इति यूट्यूब वाहिन्याः च शनिवासरे मध्याह्ने 20:01 भविष्यति। एषः कार्यक्रमः पुनः रविवासरे अपि तस्मिन् एव काले श्रोतुं शक्ष्यते इति वार्ताः।